श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 22 सर्गः। अथोवाच रघुश्रेष्ठः सागरं दारुणं वचः अद्य त्वां शोषयिष्यामि सपातालं महार्णव। शरनिर्दग्धतो यस्य परिशुष्कस्य सागरा मया शोषितसत्त्वस्य पांशुरुत्पद्यते महान्। मत्कार्मुकविसृष्टेन शरवर्षेण सागरा पारं तेद्य गमिष्यन्ति पद्भिरेव प्लवङ्गमाः। विचिन्वन् नाभिजानासि पौरुषं वापि विक्रमं दानवालय सन्तापं मत्तो नाधिगमिष्यसि। ब्राह्मेणास्त्रेण संयोज्य ब्रह्मदण्डनिभं शरं संयोज्य धनुषि श्रेष्ठे विचकर्ष महाबलः। तस्मिन् विकृष्टे सहसा राघवेण शरासने रोदसी सम्पभालेव पर्वताश्च चकम्पिरे। तमश्च लोकम् आवव्रे दिशश्च न चकासिरे परिचुक्षुभिरे चासु सरांसि सरितस्तथा। तिर्यक्च सह नक्षत्रैः सङ्गतौ चन्द्रभास्करौ भास्करांशुभिरादीप्तं तमसा च समावृतम्। प्रचकासे तदाकाशम् उल्काशतविदीपितम् अन्तरिक्षाच्च निर्घाताः निर्जग्मुः अतुलस्वनाः। पुस्फुरुश्च घना दिव्याः दिवि मारुतपङ्क्तयः बभञ्ज च तदा वृक्षान् जलदान् उद्वहन्नपि। अरुजंश्चैव शैलाग्रान् शिखराणि प्रभञ्जनः। दिवि स्पृशो महामेघाः सङ्गताः समहास्वनाः मुमुचुर्वैद्युतानग्नीन् ते महाशनयस्तदा। यानि भूतानि दृश्यानि चुक्रुषुश्चाशनेः समम् अदृश्यानि च भूतानि मुमुचुर्भैरवस्वनम्। शिशिरे चापि भूतानि संत्रस्तान्युद्विजन्ति च सम्प्रविव्यधिरे चापि न च पस्पन्दिरे भयात्। सह भूतैः सतो योर्मिः स नागः सह राक्षसः सहसा भूत्ततो वेगात् भीमवेगो महोदधिः। योजनं व्यतिचक्राम वेलामन्यत्र सम्प्लवात् तं तदा समतिक्रान्तं नातिचक्राम राघवः। समुद्धतममित्रघ्नः रामो नदनदीपतिम् ततो मध्यात् समुद्रस्य सागरः स्वयमुत्थितः उदयं हि महाशैलात् मेरोरिव दिवाकरः। पन्नगैः सह दीप्तास्यैः समुद्रः प्रत्यदृश्यत स्निग्धवैडूर्यसङ्काशः जाम्बूनदविभूषितः।
रक्तमाल्याम्बरधरः पद्मपत्रनिभेक्षणः सर्वपुष्पमयीं दिव्यां शिरसा धारयन् स्रजम् जातरूपमयैश्चैव तपनीयविभूषितैः आत्मजानाञ्च रत्नानां भूषितो भूषणोत्तमैः धातुभिर्मण्डितः शैलः विविधैः हिमवानिव एकावळीमध्यगतं तरलं पाण्डुरप्रभम् विपुलेनो रसा बिभ्रत् कौस्तुभस्य सहोदरम् आघूर्णिततरङ्गौघः कालिकानिलसङ्कुलः देवतानां सुरूपाणां नानारूपाभिरीश्वरः गङ्गासिन्धुप्रधानाभिः आपगाभिः समावृतः उद्वर्तितमहाग्राहः सम्भ्रान्तोरगराक्षसः सागरः समुपक्रम्य पूर्वमामन्त्र्य वीर्यवान् अब्रवीत् प्राञ्जलिर्वाक्यं राघवं शरपाणिनम् पृथिवी वायुराकाशम् आपो ज्योतिश्च राघव स्वभावे सौम्य तिष्ठन्ति शाश्वतं मार्गमाश्रिताः तत्स्वभावो ममाप्येषः यदगाधोऽहमप्लवः विकारस्तु भवेद्गाधः एतत्ते प्रवदाम्यहम् न कामान्न च लोभाद्वा न भयात् पार्थिवात्मजा ग्राहनक्राकुलजलं स्तम्भयेयं कथञ्चन विधास्ये राम येनापि विषहिष्ये ह्यहं तथा ग्राहान प्रहरिष्यन्ति यावत् सेना तरिष्यति हरीणां तरणे राम करिष्यामि यथा स्थलम् तमब्रवीत्तदा रामः उद्यतो हि नदीपते अमोघोऽयं महाबाणः कस्मिन् देशे निपात्यताम् रामस्य वचनं श्रुत्वा तं च दृष्ट्वा महाशरम् महोदधिर्महातेजाः राघवं वाक्यमब्रवीत् उत्तरेणावकाशोऽस्ति कश्चित् पुण्यतमो मम द्रुमकुल्य इति ख्यातः लोके ख्यातो यथा भवान् उग्रदर्शनकर्माणः बहवस्तत्र दस्यवः आभीरप्रमुखाः पापाः पिबन्ति सलिलं मम तैस्तु संस्पर्शनं पापैः न सहे पापकर्मभिः अमोघः क्रियतां राम तत्र तेषु शरोत्तमः तस्य तद्वचनं श्रुत्वा सागरस्य स राघवः मुमोच तं शरं दीप्तं वीरः सागरदर्शनात् तेन तन्मरुकान्तारं पृथिव्यां खलु विश्रुतं निपातितः शरो यत्र दीप्ताशनिसमप्रभः ननाद च तदा तत्र वसुधा शल्यपीडिता तस्मात् व्रणमुखात् तोयं
उत्पपातरसातलात् स बभूव तदा कूपः व्रण इत्यभिविश्रुतः सततं चोत्थितं तोयं समुद्रस्येव दृश्यते अवधारणशब्दश्च दारुणः समपद्यत तस्मात् तद्बाणपातेन त्वपः कुक्षिष्वशोषयत् विख्यातं त्रिषु लोकेषु मरुकान्तारमेव तत् शोषयित्वा ततः कुक्षिं रामो दशरथात्मजः वरं तस्मै ददौ विद्वान् मरवेमरविक्रमः पशव्यश्चाल्परोगश्च फलमूलरसायुतः बहुस्नेहो बहुक्षीरः सुगन्धिर्विविधौषधः एवमेतैर्गुणैर्युक्तः बहुभिः सततं मरुः रामस्य वरदानाच्च शिवः पन्था बभूवः तस्मिन् दग्धे तदा कुक्षौ समुद्रः सरितां पतिः राघवं सर्वशास्त्रज्ञम् इदं वचनमब्रवीत् अयं सौम्य नलो नाम तनुजो विश्वकर्मणः पित्रा दत्तवरः श्रीमान् प्रतिमो विश्वकर्मणा येष सेतुं महोत्साहः करोतु मयि वानरः तमहं धारयिष्यामि तथा ह्येष यथा पिता एवमुक्त्वो दधिर्नष्टः समुत्थाय नलस्तदा अब्रवीद्वानरश्रेष्ठः वाक्यं रामं महाबलः अहं सेतुं करिष्यामि विस्तीर्णे वरुणालये पितुः सामर्थ्यमास्थाय तत्त्वमाहमहोदधिः दण्ड एव परो लोके पुरुषस्येति मे मतिः धिक् क्षमाम् अकृतघ्नेषु सान्त्वं दानमथापि वा अयं हि सागरो भीमः सेतुकर्म दिदृक्षया ददौ दण्डभयाद्गाधम् राघवाय महोदधिः मम मातुर्वरो दत्तः मन्दरे विश्वकर्मणा औरसस्तस्य पुत्रोऽहं सदृशो विश्वकर्मणा स्मारितोऽस्म्यहमेतेन तत्त्वमाहमहोदधिः न चाप्यहमनुक्तो वै प्रब्रूयाम् आत्मनो गुणान् समर्थश्चाप्यहं सेतुं कर्तुं वै वरुणालये कामम् अद्यैव बध्नन्तु सेतुं वानरपुङ्गवाः ततोऽतिसृष्टा रामेण सर्वतो हर्यूथपाः अभिपेतुर्महारण्यं हृष्टाः शतसहस्रशः ते नगान्नगसङ्काशाः शाखामृगगणर्षभाः बभञ्जुः वानरास्तत्र प्रचकर्षुश्च सागरम्
ते सालैश्चाश्वकर्णैश्च धवैर्वंशैश्च वानराः कुटजैरर्जुनैस्तालैः तिलकैस्तिनिशैरपि बिल्वैश्च सप्तपर्णैश्च कर्णिकारैः सुपुष्पितैः चूतैश्चाशोकवृक्षैश्च सागरं समपूरयन् समूलांश्च विमूलांश्च पादपान् हरिसत्तमाः इन्द्रकेतूनिवोद्यम्य प्रजहृर्हरयस्तरून् तालान् दाडिमगुल्मांश्च नारिकेलान् विभीतकान् वकुलान् खदिरान् निम्बान् समाजहृः समन्ततः हस्तिमात्रान् महाकायाः पाषाणांश्च महाबलाः पर्वतांश्च समुत्पाट्य यन्त्रैः परिवहन्ति च प्रक्षिप्यमाणैरचलैः सहसा जलमुद्धतं समुत्पतितमाकाशम् उपासर्पत् ततस्ततः समुद्रं क्षोभयामासुः वानराश्च समन्ततः सूत्राण्यन्ये प्रगृह्णन्ति व्यायतं शतयोजनम् नलश्चक्रे महासेतुं मध्ये नदनदीपतेः स तथा क्रियते सेतुः वानरैर्घोरकर्मभिः दण्डानन्ये प्रगृह्णन्ति विचिन्वन्ति तथा परे वानराः शतशः तत्र रामस्याज्ञापुरःसराः मेघाभैः पर्वताग्रैश्च तृणैः काष्ठैर्बबन्धिरे पुष्पिताग्रैश्च तरुभिः सेतुं बध्नन्ति वानराः पाषाणांश्च गिरिप्रख्यान् गिरीणां शिखराणि च दृश्यन्ते परिधावन्तः गृह्यवारणसन्निभाः शिलानां क्षिप्यमाणानां शैलानां च निपात्यतां बभूव तुमुलः शब्दः तदा तस्मिन् महोदधौ कृतानि प्रथमेनाह्ना योजनानि 14 प्रहृष्टैर्गजसङ्काशैः त्वरमाणैः प्लवङ्गमैः द्वितीयेन तथा चाह्ना योजनानि तु 20 कृतानि प्लवगैस्तूर्णम् भीमकायैर्महाबलैः अह्ना तृतीयेन तथा योजनानि कृतानि च त्वरमाणैर्महाकायैः 21 च चतुर्थेन तथा चाह्ना 22 च योजनानि महावेगैः कृतानि त्वरितैस्तुतैः पंचमेन तथा चाह्ना प्लवगैः क्षिप्रकारिभिः योजनानि 23 सुवेलम् अधिकृत्य वै स वानरवरः श्रीमान् विश्वकर्मात्मजो बली
बबन्ध सागरे सेतुं यथा चास्य पिता तथा सनलेन कृतः सेतुः सागरे मकरालये शुशुभे सुभगः श्रीमान् स्वातिपथ इवाम्बरे ततो देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः आगम्य गगने तस्थुः द्रष्टुकामास्तदद्भुतम् दशयोजनविस्तीर्णम् शतयोजनमायतम् ददृशुः देवगन्धर्वाः नलसेतुं सुदुष्करम् आप्लवन्तः प्लवन्तश्च गर्जन्तश्च प्लवङ्गमाः तदचिन्त्यम् असह्यञ्च अद्भुतं रोमहर्षणम् ददृशुः सर्वभूतानि सागरे सेतुबन्धनम् तानि कोटिसहस्राणि वानराणां महौजसाम् बध्नन्तः सागरे सेतुं जग्मुः पारं महोदधेः विशालः सुकृतः श्रीमान् सुभूमिः सुसमाहितः अशोभत महासेतुः सीमन्त इव सागरे ततः पारे समुद्रस्य गदापाणिर्विभीषणः परेषाम् अभिघातार्थम् अतिष्ठत् सचिवैः सह सुग्रीवस्तु ततः प्राह रामं सत्यपराक्रमम् हनूमन्तं त्वमारोह अंगदं चापि लक्ष्मणः अयं हि विपुलो वीर सागरो मकरालयः वैहायसौ युवामेतौ वानरौ तारयिष्यतः अग्रतस्तस्य सैन्यस्य श्रीमान् रामः स लक्ष्मणः जगामधन्वी धर्मात्मा सुग्रीवेण समन्वितः अन्ये मध्ये न गच्छन्ति पार्श्वतोऽन्ये प्लवङ्गमाः सलिले प्रपतन्त्यन्ये मार्गमन्ये नलेभिरे केचिद्वैहायसगताः सुपर्णा इव पुप्लुवुः घोषेण महता तस्य सिन्धोर्घोषं समुच्छ्रितम् भीममन्तर्दधे भीमा तरन्ती हरिवाहिनी वानराणां हि सातीर्णा वाहिनी नलसेतुना तीरे निविविसे राज्ञः बहुमूलफलोदके तदद्भुतं राघवकर्म दुष्करम् समीक्ष्य देवाः सह सिद्धचारणैः उपेत्य रामं सहसा महर्षिभिः समभ्यषिञ्चन् सुशुभैः जलैः पृथक् जयस्व शत्रून् नरदेव मेदिनीं ससागरां पालय शाश्वती समाः इतीव रामं नरदेव सत्कृतं शुभैः वचोभिः विविधैरपूजयन् इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 22 सर्गः।